नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। उत्तरप्रदेशराज्यस्य नूतन नोएडा विमानपत्तनात् यात्रासेवनानि सज्जानि सन्ति। लक्नौ विमानपत्तनात् प्रस्थास्यमानम् इण्डिगो संघस्य प्रथमविमानं यात्रासेवनं कृतवत् अस्ति। नोएडा विमानपत्तने प्रथमघट्टे प्रतिवर्षं 1.2 कोटि यात्रिकान् वोढुं समर्थः भवति। भाविनि च प्रतिवर्षं 22.5 कोटि यात्रिकान् वोढुं पर्याप्तजनकं भविष्यति च। विमानपत्तननिर्माणार्थं भूदानं कृतानां 77% कर्षकाणां प्रथमदिने विमानयात्रायां भागभाक्त्वं कृताः सन्ति। ततः परम् उत्तरप्रदेश मुख्यमंत्री श्री योगी आदित्यनाथ महोदयः तेषां कर्षकाणाम् आदरं करिष्यति च। केरळराज्य स्वास्थ्य विभाग मन्त्रिणं श्री के मुरलीधरन् महोदयं फेस्बुक इति सामूहिक माध्यमद्वारा विद्वेषजनकम् अभिप्रायं कृतवन्तं CPM दलसङ्घाङ्गं प्रति रक्षिपुरुषसङ्घेन व्यवहारं कृतम् अस्ति। कोळिकोड मण्डले तामरश्शेरी देशीयं श्री विपिन् नामकं विरुध्य एव व्यवहारः कृतः अस्ति। सामूहिकमाध्यमद्वारा कलहार्थं प्रेरणां कृतवान् इति गौरवतरः व्यवहारः एव तस्य उपरि स्थापितः अस्ति। कांग्रेस् दलनेता श्री PC हबीब तंबी महोदयेन कृते औद्योगिक व्यवहार पश्चात्तले एव रक्षिपुरुषसङ्घः एषः निर्णयः करोति स्म। केरळराज्ये कोळिकोड मण्डले वर्तमानं निपा इति रोगं सम्बन्ध्य माध्यमैः कृतप्रधानवार्तायाः अधः सः स्वास्थ्यमन्त्रीं श्री के मुरलीधर महोदयं विरुध्य विद्वेषजनकं स्वाभिप्रायम् अभिप्रैति स्म। धन्यवादः।